वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तन्नमामि गजाननं। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमो नमः। तंत्रयुक्तिः प्राचीना भारतीय शोधाभिव्यक्ति पद्धतिः इत्यस्मिन् विषये उपन्यासमाला इयं भविष्यति। अस्य विषयस्य क्रमः एवं भवति, निरूपणस्वरूपम् एवं भवति। त्रिषु प्रविभागेषु विषयनिरूपणं क्रियते। प्रथमे प्रविभागे प्राचीन भारतीय बौद्धिक वातावरणम् इति विषयः, द्वितीय प्रविभागे तंत्रयुक्तीनां परिचयः, तृतीये प्रविभागे तंत्रयुक्त्यवगाहनं सोदाहरणं। किञ्चित् विस्तरेण पश्यामः चेत् प्रथमे प्रविभागे उपनिषत्सु सत्यान्वेषणनिष्ठा, ज्ञानस्फोटः प्राचीन भारतीय ग्रंथसंपत्, व्यवस्थित विचार प्रतिपादनस्य विविधशास्त्रगताः अंशाः, ततः तंत्रयुक्तीनां सूत्रपातः। द्वितीये प्रविभागे तंत्रयुक्तीनां परिचयः यत्र क्रियते तत्र तंत्रयुक्तीनां लक्षणं निरुक्तिः, तंत्रयुक्तीनां प्रविभागाः तंत्रयुक्तिः, तंत्रगुणाः, तंत्रदोषाः, अनन्तरञ्च तंत्रयुक्तीनां प्रयोगस्य इतिहासः संस्कृतसाहित्ये, तमिळ् इत्यादि साहित्येष्वपि तस्य प्रयोगः कथमासीत् इति किञ्चित् परिचाय्यते। अन्ते च तंत्रयुक्तीनां शास्त्रोक्तानि प्रयोजनान्यपि प्रस्तूयन्ते। अग्रिमे तृतीये प्रविभागे तावत् तंत्रयुक्त्यवगाहनं सोदाहरणं, तत्र ग्रन्थगतविचाराणां निर्माणाय 11 युक्तयः सोदाहरणं निरूप्यन्ते। ग्रन्थगतस्वरूपव्यवस्थापनाय स्ट्रक्चर् इति उच्यते 12 युक्तयः निरूप्यन्ते सोदाहरणं। ग्रन्थगतभाषापरिष्काराय शोधग्रन्थगतभाषापरिष्काराय 9 युक्तयः याः भवन्ति तासाम् उपस्थापनं क्रियते। तंत्रगुणानां तंत्रदोषाणां च तदनन्तरं प्रतिपादनम्, अन्ते च शोधलेखानां रचने तंत्रयुक्तीनाम् उपयुक्तता कथम् इति अयं विषयप्रतिपादनक्रमः प्रतिज्ञायते। आदौ प्रथमः प्रविभागः प्राचीनभारते ज्ञानप्रेरकं बौद्धिकं वातावरणम् इति। तंत्रयुक्तयः तु शोधविषयिण्यः, शोधस्य अभिव्यक्तिः कथम् इति। एवं चेत् तत्पूर्वं शोधस्य वातावरणं, रिसर्च इत्यस्य वातावरणं तत्र अपेक्षितं। तदन्तर कथं तत्र अभिव्यक्तेः विचारः आगच्छति। अतः अत्र ज्ञानस्य मूलं किं, ज्ञानस्य मूलं वेदसाहित्यं, तत्रैव तत्र शोधकार्यस्य सत्यान्वेषणस्य च स्वातन्त्र्यस्य, विचारस्वातन्त्र्यस्य च कथं तत्र प्रेरणा आसीत्, स्वातन्त्र्यमासीत् इति वयं द्रष्टुं शक्नुमः। अयमेकः ऋग्वेदमन्त्रः तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगं संजभार इति। तत्र सूर्यस्य तदेव देवत्वम् इति उच्यते। सूर्यः देवत्वेन पूज्यते। कथम् इति चेत् मध्याकर्तोर्विततं संजभार इति। तन्नाम सूर्यः मध्याकर्तोः, तन्नाम कश्चन कार्यं कुर्वाणः भवति, तन्मध्ये अपरिसमाप्ते एव कृष्यादि लक्षणस्य, अत्र भाष्ये अपि भवन्तः द्रष्टुमर्हन्ति, प्रारब्ध अपरिसमाप्तस्य कृष्यादिलक्षणस्य कर्मणः मध्ये अपरिसमाप्ते एव तस्मिन् कर्मणि विततं विस्तीर्णं स्वकीयं रश्मिजालं
अस्तं गच्छन् सूर्यः संजभार अस्माल्लोकात् स्वात्मनि उपसंहरति इति। कश्चन कृषिकः कार्यं कुर्वाणः भवति, तस्य कार्यं न समाप्तं, ततः पूर्वमेव सूर्यः अस्तं गच्छति, तर्हि सूर्यः स्वतन्त्रः, सः कमपि कस्यापि प्रतीक्षां न करोति, स्वतन्त्रः, तत्सूर्यस्य देवत्वम्। अत एव भाष्यकाराः सायणाचार्याः कथयन्ति ईदृशं स्वातन्त्र्यं महिमा च सूर्यव्यतिरिक्तस्य कस्य अस्ति न कस्यापि। सूर्य एव ईदृशं स्वातन्त्र्यं महिमानञ्च अवगाहते इति। अत्र तावत् तात्पर्यमिदं स्वातन्त्र्यं यदस्ति ततः देवत्वम् इति सूचना लभ्यते। तर्हि एतादृशस्वातन्त्र्यस्य देवत्वेन परिकीर्तनम् एव अस्माकं प्राचीनवेदमूलस्य तात्पर्यम् इति इतः गन्तुं शक्यते। एतादृशं स्वातन्त्र्यं कस्यापि बद्धता नास्ति, शास्त्राणां नियमानां परिपालनं तु अवश्यं कर्तव्यं, परन्तु तन्मध्ये चिन्तनस्वातन्त्र्यं यद् आवश्यकं तत् प्रायः एतत् सूचयति। अतः एव अग्रे ज्ञानस्फोटः जातः, यतोहि तादृशं स्वातन्त्र्यम् आसीत् चिन्तनस्य, स्वातन्त्र्यमेव देवत्वम् इति वयं द्रष्टुं शक्नुमः। स्वातन्त्र्येणैव देवत्वम् इति। अग्रे उपनिषत्सु अपि तादृशविचारस्वातन्त्र्यं, सत्यस्य अन्वेषणं तत्सर्वम् अस्माभिः द्रष्टुं शक्यते। विशिष्य उपनिषत्सु द्रष्टुं शक्यते। उपनिषदः एव तत्र सर्वासाम् अस्माकं तत्र ज्ञान मूलानां, सर्वेषां ज्ञानमूलानां स्रोतः। उपनिषदः स्वामी विवेकानन्दः कथयति, देर् इस् नाट् वन् फुल् ग्रोन् ऐडियल् that cannot be traced back to the same source Upanishads iti. ब्लूमफील्ड अपि तथैव कथयति, आस्तिकाः नास्तिकाः इति सर्वेपि उपनिषत्स्वेव स्वस्य मूलं पश्यन्ति। तादृशे उपनिषत् साहित्ये अपि एतादृशं विचारस्वातन्त्र्यं, सत्यान्वेषणनिष्ठा एतत् सर्वं द्रष्टुं शक्यते। कानिचन उदाहरणानि प्रस्तौमि। वाक्यैः प्रकाशितं सत्यान्वेषणम्, उपनिषद्वाक्यैः प्रकाशितं सत्यान्वेषणम्, औपनिषददृष्टान्तैः प्रकाशितं सत्यान्वेषणमिति द्विप्रकारकं द्रष्टुं शक्यते। नाम एतत् सर्वं पुनः स्मार्यते। एतादृशं स्वातन्त्र्यं, ज्ञाननिष्ठा, सत्यान्वेषणनिष्ठा यदि न स्यात् तर्हि शोधाभिव्यक्तिः वा, तदर्थं विद्यमान मेथडालजी वा, तस्य सर्वस्यापि आवश्यकता एव न भवति। यतः ईदृशं वातावरणम् आसीत्, ईदृशी सत्यान्वेषणनिष्ठा आसीत्, तेनैव प्रेरिताः वयं तत्र तन्त्रयुक्त्यादि तत्र शोधाभिव्यक्ति पद्धतीनाम् अवलोकनं वयम् अग्रे काले पश्यामः। अतः तस्य मूलम् अस्माभिः सम्यक् अवगन्तव्यं भवति। मध्ये कुतश्चित् तन्त्रयुक्तयः अकस्मात् उद्भूताः इति न, एवं वैदिकमूलात्, वैदिकज्ञानान्वेषणमूलात्, सत्यान्वेषणमूलात्, स्वतन्त्रचिन्तनमूलात् तन्त्रयुक्तीनाम् उद्गमः जातः इत्यवगन्तव्यं। तदर्थम् इदं सर्वं प्रकाश्यमानं वर्तते। अतः तत् पुनः तत् स्मार्यते। पश्यामः उपनिषद्वाक्येषु हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं तत्त्वं पूषन्नपावृणु सत्यधर्माय दृष्टये इति, यां त्वमापः सत्यधृतिर्बतासि इति कठोपनिषदि। छान्दोग्ये तावत् एष तु वा अतिवदति यः सत्येन अतिवदति इति छान्दोग्ये। सत्यमेव जयते नानृतं सत्येन पन्था विततो देवयानः इति सर्वत्र सत्यधृतिः, सत्यधर्मः, सत्येन अतिवदनं सत्यमेव जयते इति सत्यस्य अन्वेषणे, सत्यस्य प्रेरणे, प्रोत्साहने च अस्माभिः उपनिषत्सु विपुलतया उदाहरणानि, वाक्यानि दृश्यन्ते। एवं उपनिषद्गत संवादेषु विद्यमानपात्राणामपि सा सत्यान्वेषणनिष्ठा दृश्यते। किञ्चित् सत्यम् अन्वेष्टव्यं चेत् तत्र दौर्मनस्यं तत् परित्यक्तव्यं। नाम किञ्चित् निरीक्षितं न लभ्यते तर्हि तत्र डिसपायिण्ट्मेण्ट् इति भूत्वा गच्छन्ति जनाः। तथा न, दौर्मनस्यं न भवेत्।
आरम्भे कदाचित् वैफल्यं भवति चेत् तेन दौर्मनस्यम् इति अनुभूयते, पुनः सत्यान्वेषणं कर्तुं न शक्यते। पुनः पुनः प्रतिहन्यमानाः प्रारब्धम् उत्तमजना न परित्यजन्ति इति तादृशं तत्र अपरित्यागरूपं तत्र परिश्रमम् अपेक्षते सत्यान्वेषणं। तद्विषये उपनिषत्सु वयं पश्यामः। तपसा ब्रह्मचर्येण श्रद्धया यथाकामं प्रश्नान् पृच्छत इति। प्रश्नोपनिषदि 6 शिष्याः गुरुं पिप्पलादम् उपसन्नाः तत्र परब्रह्मविषये बोधयतु इति यदा पृच्छन्ति, तपसा ब्रह्मचर्येण श्रद्धया संवत्सरं संवत्स्यथ। गच्छन्तु, इदानीं न वदामि, 1 वर्षं यावत् तपः क्रियतां, ब्रह्मचर्यपालनं क्रियतां, श्रद्धायाः वर्धनं क्रियतां, तदनन्तरम् आगच्छन्तु, अहं सत्यं यत् पृष्टं तत् कथयिष्यामि इति। यदा कश्चन प्रश्नस्य उत्तरं न ददाति, 1 वर्षं तपः करोतु इति वदति, तर्हि जनाः सामान्यतः तत्र मनसः उत्साहं परित्यजन्ति। परन्तु ते सर्वेपि 6 शिष्याः औपनिषदाः 1 वर्षं गुरुणा उपदिष्टेन मार्गेण दौर्मनस्येन विना तपः ब्रह्मचर्यं श्रद्धां च स्वात्मनि वर्धयन्तः पुनः आगताः। एतद् दौर्मनस्येन विना पुनरागमनं, तत् सत्यनिष्ठायाः अयम् एकः अंशः, क्षान्त्या सत्यविचारः इति। पुनः छान्दोग्योपनिषदि पुत्रः श्वेतकेतुः पितरं पृच्छति। पिता यदा तत्त्वमसि श्वेतकेतो इति वदति, तदा पितरं सः पुत्रः पृच्छति, भूय एव मा भगवान् विज्ञापयतु इति, भगवन् विज्ञापयतु इति। नाम पुनः मां बोधयतु इति 9 कृत्वा 9 वारं समानमेव प्रश्नं नूतनप्रकारेणापि न पृच्छति, समानमेव वाक्यं वदति, भूय एव मा भगवन् विज्ञापयतु इति। एवं पुनः पुनः समानः प्रश्नः पृष्टः, क्षान्तिं न त्यजति, क्षमां न त्यजति पिता, सत्यं बोधनीयम् इति कृत्वा प्रतिवारमपि नूतनेन प्रकारेण बोधयति। तर्हि सत्यान्वेषणे शिष्याणां यथा तत्र दौर्मनस्यं विना सः भावः भवति, एवम् औपनिषदानाम् आचार्याणामपि तत्र दौर्मनस्यम् अथवा तत्र क्षान्तिपरित्यागः न आसीत्। ते बहु सन्तोषेण पुनः पुनः प्रकारान्तरेण तदेव तत्त्वं यावत् तस्य अवगाहनं बोधितवन्तः। पुनः वयं तत्र प्रश्नोपनिषदि एव पश्यामः, प्रश्नस्वीकारभावः। केचन प्रश्नान् पृच्छन्ति चेत् न प्रश्नाः न प्रष्टव्याः, केवलं मम प्रवचनं श्रोतव्यम् इति न, आदौ अपि दृष्टवन्तः। यथाकामं प्रश्नान् पृच्छत इति प्रश्नस्य प्रोत्साहनं। प्रश्नस्य प्रोत्साहनम् अस्ति चेदेव सत्यान्वेषणम् अग्रे प्रवर्तते। प्रश्नाः यदि हन्यन्ते निहन्यन्ते तर्हि ज्ञानस्य वर्धनं कथम्? अतिप्रश्नान् पृच्छसि ब्रह्मिष्ठोऽसि इत्यपि प्रश्नोपनिषद्वाक्यं। तस्मात् प्रश्नस्वीकारभावः, अनुत्तरितप्रश्नानां शल्यत्वमपि आसीत्। नाम तस्याम् एव उपनिषदि तत्र सुकेशा इति कश्चन भवति, यस्य समीपं कश्चन षोडशकलः पुरुषः तद्विषये ज्ञायते वा इति हिरण्यनाभ आख्येन क्षत्रियेण प्रश्नः पृच्छ्यते। सः तस्य उत्तरं न जानाति, सुकेशा। तर्हि यः प्रश्नः अनुत्तरितः शल्यमिव आविद्धम् इति आचार्याणां शङ्करभगवत्पादानाम् इदं वचनं। तर्हि अनुत्तरितप्रश्नः मनसि शल्यरूपेण तिष्ठति, तदर्थं मम प्रश्नानाम् उत्तरं प्रयच्छतु इति आचार्यं पिप्पलादं सुकेशा पृच्छति। इत्येवं यावत्पर्यन्तं प्रश्नाः शल्यरूपेण मनसि विद्धाः भवन्ति तावत्पर्यन्तं समाधानं नास्ति। अतः एतत् सर्वं सूचयति उपनिषत्सु कथं तादृशं बौद्धिकं वातावरणं सत्यान्वेषणप्रेरकमासीदिति। एतेन किं भवति? स्वाभाविकतया नानाविषयेषु नानाशास्त्रेषु
ज्ञानविस्फोटनम् एव जातं, ज्ञानस्फोटः एव, एक्स्प्लोषन् आफ् नालेड्ज् इति वक्तुं शक्यते। तेन प्राचीनभारतस्य ग्रन्थसमृद्धिः महती। 14 विद्यास्थानानि इति वयं पश्यामः। केवलम् आध्यात्मिकविद्याः इत्येव न, कृष्णः भगवान् अध्यात्मविद्यानाम् इति वदति। अध्यात्मविद्यायाः परविद्यात्वम् अस्त्येव। एवञ्चेत् अपरविद्याः त्यक्ताः वा इति चेत् न, अन्यविषयेष्वपि विद्याः विवृद्धाः एव जाताः एतादृशसत्यान्वेषणनिष्ठया। अङ्गानि 4 वेदाः, मीमांसा न्यायविस्तरः, पुराणं धर्मशास्त्रञ्च विद्या ह्येताश्चतुर्दश इति। पुनः आयुर्वेदः, धनुर्वेदः, गान्धर्ववेदः इति च ते त्रयः, अर्थशास्त्रं चतुर्थं तु विद्या ह्यष्टादशैव ताः। एवम् 18 विद्यास्थानानि, 4 वेदाः, 6 वेदाङ्गानि, अनन्तरं मीमांसा, न्यायः, पुराणं, धर्मशास्त्रम् इति तत्र उपाङ्गानि, आयुर्वेदः, धनुर्वेदः, गान्धर्ववेदः, अर्थशास्त्रम् इति उपवेदाः इत्येवं कृत्वा विद्यास्थानान्येव 18। तत्र स्वस्व उपशाखाभिः तद् एकैकमपि विद्यास्थानं सम्पन्नं। तत्रापि पुनः अनन्तग्रन्थसम्पत्तिः तत्र वर्तते। अयमेव ज्ञानविस्फोटः इत्युच्यते। एवम् अत्र द्रष्टुं शक्यते। ऋग्वेदः 10,000-अधिकमन्त्राः, यजुर्वेदे अपि सामवेदेपि, तत्रापि यजुर्वेदे शुक्लः कृष्णः इति विभागः, सहस्रवर्तमा साम इत्युच्यते। अथर्ववेदस्यापि संहिता, ब्राह्मण, आरण्यकादीनां विषयविस्तारः। एवं वेदाङ्गानामपि वैशाल्यम् अस्माभिः द्रष्टुं शक्यते। उच्चारणशास्त्रं, व्याकरणशास्त्रं, छन्दशास्त्रं, शब्दार्थविचारबोधकं, निरुक्तशास्त्रं, कालगणनाशास्त्रं, ज्योतिषं, कर्मविधानशास्त्रं, कल्पः, तत्रापि नानाविध सूत्राणि, कल्पसूत्राणि, आपस्तम्भस्य, बोधायनस्य, सत्याषाढस्य, आश्वलायनस्य इत्येवम् अत्यन्तं विशालः अत्र वेदाङ्गग्रन्थानां तत्र समूहः इति वक्तुं शक्यते। एवमेव उपाङ्गगङ्गाप्रवाहः इत्यपि वक्तुं शक्यते। मीमांसायां कियन्तः ग्रन्थाः, न्यायशास्त्रे प्राचीनन्यायशास्त्रं, नव्यन्यायं न्यायशास्त्रमिति, साङ्ख्ये, योगे, पुराणानि तु कियन्ति, इतिहासः, धर्मशास्त्रम् इत्येवम् उपाङ्गगङ्गाप्रवाहः। उपवेदविपुलता अपि अस्ति। आयुर्वेदेपि नैके ग्रन्थाः, धनुर्वेदग्रन्थाः, गान्धर्ववेदग्रन्थाः, अर्थशास्त्रे अपि तत्र कौटिल्यस्य, कामान्दकस्य, एवं नाना आचार्याणामपि तत्र ग्रन्थाः समुत्पन्नाः। सर्वस्यापि मूलं तत्र उपनिषत्सु या सत्यान्वेषणनिष्ठा, यश्च वेदे स्वातन्त्र्यविचारः दत्तः, अतः तत्सर्वमेव प्रेरकम् एतादृश तत्र नानाशास्त्रविषयविस्फोटनस्य ग्रन्थराशेः प्राप्तेः कारणम्। अन्ये अपि आधुनिकाः जनाः तत्र संहितां कम्पैलेशन् कर्तुं प्रयत्नं कृतवन्तः। उदाहरणार्थं सेन्सस् आफ् एक्साक्ट् सैन्सस् डेविड् पिङ्ग्री कृतवान्। तत्र विशिष्य ज्योतिषशास्त्रस्य, गणितशास्त्रस्य सङ्ग्रहः, तदर्थं 5 वाल्यूम्स्। एन्सैक्लोपीडिया ऑफ इंडियन फिलासफी, भारतीय दर्शनशास्त्रस्य तत्र विषयाणाम् आकरः महान् प्रवर्धमानः अस्ति। 27 वाल्यूम्स् इत्येवं आधुनिकपरिगणनादृष्ट्यापि कियन्ति शास्त्राणि संस्कृतभाषायां, संस्कृत एंड साइंसेस्, संस्कृत एंड आर्ट्स्, संस्कृत एंड रिलीजियन्, संस्कृत एंड ह्यूमैनिटीज़, संस्कृत एंड मेटाफिजिकल सब्जेक्ट्स् इत्येवं नानाशास्त्रेषु यथा मया उक्तं पराविद्यायां यथा प्रवेशः तथा अपराविद्या या अस्ति तत्रापि विषयवैशाल्यम् अस्माभिः द्रष्टुं शक्यते। एवं अस्माभिः प्राचीनभारतीयबौद्धिकवातावरणम् इत्यस्मिन् विषये संक्षेपतः तत्र प्रारम्भिकः परिचयः प्राप्तः। अत्र उपनिषदाम् आधारेण तत्रत्य सत्यान्वेषणनिष्ठया ततः ज्ञानस्फोटनं यज्जातं तद्दृष्टम् इति। इतः अग्रे वयं व्यवस्थित एवं ग्रन्थप्रतिपादनस्य विविधशास्त्रगताः अंशाः इति वयं पश्यामः। ज्ञानस्फोटनं तु जातं, तत्र इदं यत् ज्ञानस्फोटनं
नानाशास्त्रेषु यस्य च अभिव्यक्तिः अभूत् तत् अव्यवस्थितमासीद् वा सुव्यवस्थितमासीद् वा इति। प्रायः इतः स्थित्वा सुव्यवस्थितम् इत्येव वक्तुं शक्यते। यतोहि वयं पश्यामः तत्र नाना प्रविभागाः, तत्र यथा अस्माभिः दृष्टं तत्र वेदाः, वेदानां परिरक्षणाय वेदाङ्गानां तत्र उद्भवः, अनन्तरं वेदाङ्गानामपि पुनः विषयविस्तरः अस्माभिः दृष्टः तत्र उपाङ्गेषु, अनन्तरं वेदस्यैव पुनः विचारविस्तारः उपवेदानां द्वारा इत्येवं तत्र विषयप्रविभागेनैव अस्माभिः द्रष्टुं शक्यते यत् अत्र काचित् व्यवस्था आसीदिति। अन्योपि कश्चन विषयः द्रष्टव्यः अवधानार्हः भवति यत् अयं यः महान् ग्रन्थसङ्ग्रहः वर्तते, ज्ञानसङ्ग्रहः वर्तते, अद्यापि उपलभ्यते। नाम सहस्राधिकवर्षेभ्यः पूर्वम् एते सर्वेपि विचाराः तत्र आविष्कृताः, आविर्भूताः ऋषीणां प्राचीनानाम् आचार्याणां तत्र मुखारविन्दात् निर्गताः, तेषां शोधकार्यात् समुद्भूताः अद्यावधि उपलभ्यन्ते। तस्य किं कारणं स्यात्? यदि अव्यवस्थिततया तेषां यदि अभिव्यक्तिः अभविष्यत् तर्हि तदानीमेव विलीनं जातं स्यात्। किन्तु सर्वेषामपि तत्र कश्चन सुव्यवस्थितः क्रमः आसीत्, तेन कारणेन अद्यावधि तस्य उपलब्धिः अस्ति इति वक्तुं शक्यते। तन्नाम कश्चन वस्त्राणि सज्जीकरोति, वस्त्राणि सम्यक् पुटीकृत्य तत्र स्यूतादिषु सम्यक् यदि निदधाति तर्हि तस्य प्रयाणे सौकर्यं भवति। अव्यवस्थितरूपेण वस्त्राणां वा पुस्तकानां वा यदि सङ्ग्रहः कृतः स्यात् तर्हि तद् शीघ्रं भ्रश्यति, नश्यति च। एतत्तु लौकिकं किञ्चन सामान्यम् उदाहरणम्। एवमेव वयं शास्त्रदृष्ट्यापि पश्यामः चेत् यत्किञ्चित् व्यवस्थितरूपेण आयोजितं भवति तस्यैव तत्र वंशानुवंशरूपेण तत्र अग्रे आनयनं शक्यम्। एवञ्च इयं प्राचीना विशाला ग्रन्थसम्पत् अद्यापि विपुलतया उपलभ्यते इत्यस्मादेव हेतोः अस्माभिः चिन्तयितुं शक्यते काचित् व्यवस्था आसीत्, यया व्यवस्थया एते सर्वेपि विचाराः सङ्ग्रथिताः आसन्। एवञ्च यदि सङ्ग्रथिताः सम्यक् अग्रे सारयितुमपि ततः सौकर्यं भवति। तस्मात् वयं ग्रन्थसम्पद्विषये चिन्तितवन्तः। इतः अस्माभिः तत्र इयं ग्रन्थसम्पत् कैः सूत्रैः तत्र निबद्धा इति अस्माभिः व्यवस्थाविषये इदानीं चिन्तनीयमस्ति। इदानीं वयं यदा मेथडालजी इति वदामः तत् मेथडालजी विषये अस्माभिः तत्सर्वं तत्र स्क्याफोल्डिङ्ग् इति उच्यते आङ्ग्लभाषायां। यदि गृहनिर्माणं कर्तव्यम् अथवा पेण्टिङ्ग् इत्यादि कर्तव्यं, तत्र वर्णलेपनादिकं करणीयं, तत्र किञ्चित् सपोर्ट् सिस्टम् भवेत्। तदस्ति चेदेव तत्र सर्वत्र कार्यं सम्यक् भवति। यस्योपरि आरुह्य आरुह्य जनाः नानास्तरेषु कार्यं कर्तुं शक्नुवन्ति। तस्मात् कारणात् तादृश स्क्याफोल्डिङ्ग् इति यदुच्यते तत् स्थाने तन्त्रयुक्तयः वर्तन्ते। प्राचीनग्रन्थसम्पद् भवतु नाम तस्य काचित् पद्धतिः अपि भवतु नाम अधुना तेन किम् इति अपि कश्चन प्रश्नः भवितुमर्हति। तद्विषयेपि प्रसक्तस्य तस्य किञ्चित् उत्तरम् अत्रैव चिन्तनीयं। तस्याः पद्धतेः अवगमनेन किं भवति इति चेत् अधुना सर्वत्र IKS इति विषये तत्र महती अभिरुचिः उत्पन्ना अस्ति। भारतीयज्ञानपरम्परा विषये अभिरुचिः
वर्धिता अस्ति। भारतीय ज्ञानपरम्परागत विषयाणाम् अवगमनं कथम्, अनुवादं कृत्वा पठामः वा, कथं तत्र प्रवेशः स्यात् अस्माकम् इति चेत्, यया पद्धत्या ते ग्रन्थाः तद् ज्ञानं संग्रथितमासीत् तद्यदि ज्ञातं स्यात् तस्य अनावरणं, तत्र विद्यमानज्ञानस्य अनावरणमपि सुकरं भवति। यया पद्धत्या एन्कोडिङ्ग् जातं तां पद्धतिं वयं जानीमः चेत् ततः डीकोडिङ्ग् अपि सम्यक् भवितुमर्हति। तस्मात् एभिः कारणैः अस्माभिः तत्र भारतीय शोधाभिव्यक्तिपद्धतिविषये अवश्यमेव ज्ञातव्यं। तृतीयमपि किञ्चन कारणमस्ति यदर्थम् इदं तत्र शोधाभिव्यक्तिपद्धतीनां विषये ज्ञातव्यमस्ति। अधुना अपि नानाविषयेषु शोधकार्यं प्रवर्तते। रिसर्च् एण्ड् डेवलप्मेण्ट्, शोधेनैव मानवसमूहस्य अग्रे अग्रे गमनमस्ति। तस्मात् याः प्राचीनयुक्तयः पद्धतयः आसन् तासाम् अधुना उपयोगः भवितुमर्हति वा, तर्हि केन क्रमेण तस्य उपयोगः भवितुमर्हति, ततः ज्ञातव्याः अंशाः, मेथडालजि आफ् रिसर्च् तत् किम् इत्यपि ज्ञातुं शक्यते। इत्येवं एभिस्त्रिभिः कारणैः, तन्नाम प्राचीनज्ञानम् अधुनापि आगतं, का पद्धतिः आसीत् इति जिज्ञासा शमनाय, प्राचीनविषयाणाम् एन्कोडिङ्ग् येन रूपेण जातं तस्य डीकोडिङ्ग् कर्तुमपि पद्धतेः ज्ञानम् आवश्यकं, यदि ततः ज्ञानम् अस्माभिः अधुना प्राप्तव्यं। तृतीयं तावत् अधुनापि ताः पद्धतयः आधुनिकशोधकार्याय प्रयोक्तुं शक्याः वा, एवं चेत् ताः पद्धतयः काः, शोधाभिव्यक्तिपद्धतयः काः इत्येवम् एतत् कारणत्रयम् अस्ति अस्माकम् अग्रे व्यवस्थितविचारप्रतिपादनस्य यानि सूत्राणि, ये अंशाः विविधशास्त्रगताः आसन् तद्विषये इदम् ज्ञातव्यम् इत्यस्य एतानि त्रीणि कारणानि तत्सम्बद्धतया एव तन्त्रयुक्तीनामपि अध्ययनं नितान्तम् औचित्यम् आवहति।